ॐ दिक्पालाचिन्वच्चिन्न अनन्तचिन्मात्रमूर्तये स्वानुभूतेक्मानाय नमः शान्ताय तेजसे। सर्वेभ्यो नमो नमः। सर्वेभ्यः वन्दनानि। अतिथिवर्याः, मान्याः निर्देशकवर्याः, योजना संयोजकाः, परिकल्पकाः, सहभागिनो जनाः, सर्वेभ्यः मम सस्नेहम् अभिवादनम्। उत्तर प्रदेश संस्कृत संस्थान लखनऊ द्वारा प्रतिमासं सञ्चाल्यमानानां संस्कृत भाषा शिक्षण कक्षाणाम् अगस्त मासीय समापने अहं नीलाक्षी श्रीवास्तवा भवतः सर्वान् अपि सादरम् अभिनन्द्य च धन्यताम् अनुभवामि। सरस्वती महाभागे विद्ये कमललोचने विद्यारूपी विशालाक्षी विद्यां देहि नमोस्तुते। विद्यां देहि नमोस्तुते। सर्वादौ विद्यारम्भे वाणीदेव्याः स्मरणम् आवश्यकम् इत्यतः प्रप्रथमम् अपयं श्रीमतीं नीलं श्रीवास्तवा महाभागाम् आमन्त्रयामि। कृपया सरस्वती वन्दनां प्रस्तुत्य कार्यक्रमं मङ्गलमयं करोतु। श्रीमती नीलं श्रीवास्तवा महोदया। नमो नमः सर्वेभ्यः। सरस्वती वन्दना। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निर्विशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमाम् आद्यां जगद्व्यापिनी वीणापुस्तकधारिणी अभयदाम् जाड्यान्धकारापहा हस्ते स्फाटिकमालिकां विदधति पद्मासने संस्थितां वन्दे तां परमेश्वरी भगवतीं सिद्धिप्रदां शारदाम् सिद्धिप्रदां शारदाम्। धन्यवादः। भवत्यै अपि धन्यवादः महोदय। अधुना रहमती महाभागा संस्थानगीतिकां गास्यति। संस्थायाः गौरवं वर्धयित्वा सर्वेषां हृदयं स्पृशतु इति अहं भवती सस्नेहम् अनुरुन्धे। श्रीमती रहमती महोदये। सर्वेभ्यो नमो नमः। श्रुतिसारे भारे विचारे हारं ग्राहयत् प्रतिपलमलम् निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनय श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीय रचना सारकं गुडिमन्दिरम्
भवभूति पंचम वेद भारत भाव भावन चंदिरम कवि कालिदास कला कलापम दर्शयत् कवि संस्कृतम् संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतम् प्राकृत कवित्व विकासकम् मृदुपालिका विभावकम् पुरुषार्थ पथ संसर्जकम् प्रादेशिकम् गुरुदर्शकम् भाषा प्रसारण धर्मलीनम् लौकिकम् बुध भावितम् संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतम् योग प्रयोग पुरोहितादि सुराष्ट्र वैभव रक्षकम् निद्रानिमीलित चक्षुषाम् द्रुतमेव नेत्र विमोचकम् साहित्य दर्शन मूल भीति नवीन गुण कवि गुण शोधकम् संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तर प्रदेश जमद्भुतम् कोटिशः धन्यवादाः रहमती महोदये। संस्थानगीतिकायाः परम् अधुना क्रमः आयाति वाचिकः स्वागतम्। चक्षुर्दद्यान् मनो दद्यात् वाचं दद्यात् सुभाषितम् उत्थाय चासनं दद्यात् एष धर्मः सनातनः। आतिथ्यं भारतीये संस्कृतेः महान् कश्चन संस्कारः अस्ति। अतिथि देवो भव इति वाक्यस्माकं मार्गदर्शकम्। अधुना वयं समाकारयामः समन्वयकं श्रीमन्तं धीवन्तं दिव्यरञ्जनं महोदयं यश्च अस्मान् सर्वदैव स्वकं मार्गदर्शनं प्रदाय उपकरोति। तं महोदयम् आमन्त्रयामो वाचिकस्वागतार्थं श्रीमते दिव्यरञ्जन महाभागे। वन्दे संस्कृतमातरम्। महादयं हर्षस्य विषयः 12 दिनात्मकम् एतत् सत्रम् अद्य सम्पन्नतां याति। तत्र सम्पन्नता इत्युक्ते न तु समापनम् अपि तु कश्चन पुनः नूतनतायाः आरम्भः इति अहं मन्ये। अस्मिन् सत्रे ये उपस्थिताः सन्ति सर्वादौ अहम् अस्मन् निदेशकानां श्रीमतां विनय श्रीवास्तव वर्याणाम् अस्मिन् सत्रे स्वागतं व्याहरामि। अथ च काचित् सूक्ति वर्तते। निजहृदि विकसन्तः सन्ति सन्तः कियन्तः एतादृशाः सम्माननीयाः विद्वांसः अपि अत्र उपस्थिताः वर्तन्ते। तेषु मुख्य अतिथिपदम् अलङ्कुर्वन्तः सन्ति श्री लक्ष्मण संस्कृत महाविद्यालयस्य प्राचार्याः अथ च उत्तराखण्ड संस्कृत शिक्षक संघस्य अध्यक्षाः गोक्रांति मंचस्य राष्ट्रीय प्रवक्तारः देहरादून जनपद अध्यक्षाः संस्कृत भारत्याः महान्तः संस्कृत विद्वांसः सम्माननीयाः डॉक्टर रामभूषण विजलवाण महोदयाः उत्तर प्रदेश संस्कृत संस्थान पक्षतः
अहं तेषां हार्दं स्वागतं व्याहरामि। पुनश्च विशिष्टातिथिपदम् अलङ्कुर्वन्तः सन्ति उत्तराखण्ड विद्वत्सभायाः अध्यक्षचराः धर्मज्योतिष भागवत कर्मकाण्डादि विषयेषु प्रवीणाः महान्तः संस्कृतज्ञः विद्वांसः श्रद्धेयाः आचार्य विजेन्द्र प्रसाद ममगाई महोदयाः तेषामपि अहम् अस्मिन् सत्रे हार्दं स्वागतं व्याहरामि। पुनश्च येषां मार्गदर्शने एषा योजना गृहे गृहे संस्कृतमिति योजना प्रचलति, निर्विघ्नतया प्रचलति, एतादृशाः सम्मान्याः योजना प्रभारिणः श्रीमन्तः भगवान सिंह चौहान वर्याः तेषामपि अहं हार्दं स्वागतं व्याहरामि। अथ च अस्माकं संस्थानस्य एव वरिष्ठ प्रशासनिक अधिकारिणां श्रीमतां दिनेश मिश्र वर्याणां, प्रशासनिक अधिकारिणां श्रीमतां जगदानंद झा वर्याणां, योजना सर्वेक्षकाणां श्रीमतां महेंद्र कुमार पाठक वर्याणां, प्रशिक्षण प्रमुखानां श्रीमतां सुधिष्ठ मिश्र वर्याणामपि अहं हार्दं स्वागतं व्याहरामि। तथैव अस्य सत्रस्य संयोजकाः, अस्याः योजनायाः समन्वयकाः डॉक्टर अनिल कुमार गौतम वर्याणां, श्रीमतां धीरज मैठाणी वर्याणां, सुश्री राधा शर्मा वर्याणां, अस्य कार्यालयतः येषां सहयोगं वयं समेपि प्राप्नुमः, कार्यालयपक्षतः यापि सहायता अपेक्षिता भवति ते सर्वदैव कुर्वन्तः भवन्ति। श्री शान्तनु मिश्र वर्याणां, शिवम गुप्त वर्याणां च हार्दं स्वागतं व्याहरामि। तदनन्तरम् अत्र उपस्थितानां समेषामपि प्रशिक्षकाणां येषां सहयोगं सर्वदा वयं प्राप्नुमः, ये अहर्निशं परिश्रमेण, महता परिश्रमेण संस्कृतस्य प्रचाराय प्रसाराय, संस्कृतं पाठयितुं शिक्षयितुं च प्रयत्नशीलाः वर्तन्ते, तादृशाणां समेषामपि प्रशिक्षकाणाम्, अथ च अस्माकं ये ऑनलाइन प्रशिक्षकाः सन्ति तेषामपि सहयोगं वयं प्राप्नुमः। तकनीकी सहायतायां महेंद्र मिश्र वर्याणां समेषामपि अहं हार्दं स्वागतं व्याहरामि। अथ च अत्र ये छात्राः उपस्थिताः सन्ति यान् विना एषा योजना न कदाचित् संभवेत्, येपि केन्द्राध्यक्षाः सन्ति, प्राचार्याः सन्ति, तेषां समेषामपि अहम् उत्तरप्रदेश संस्कृत संस्थान पक्षतः हार्दं स्वागतं व्याहरामि। पुनरेकवारं समेषां स्वागतम् एकस्वरेण। ये अत्र उपस्थिताः सन्ति, ये अत्र साक्षात् उपस्थिताः न सन्ति परं वचसा कर्मणा धिया अस्माकं सहयोगं कुर्वन्तः सन्ति सर्वदैव, तेषां समेषामपि स्वागतं व्याहरन् स्वां गिरां विरमामि। धन्यवादः। समागतेभ्यः अतिथेभ्यः स्वागतीकृतवद्भ्यः श्रीमन्तं दिव्यरञ्जन महोदयेभ्यः अहं धन्यवादं विज्ञापयामि। भूरिशस्ते धन्यवादाः महोदय। वागुपुष्पैः स्वागतोत्तरं गीतेनापि स्वागतं भवतां समागतानाम् इति धियाम् अहं गंगोत्री शुक्ला महोदयां प्रार्थयामि कृपया मधुरस्वरेण स्वागतगीतं प्रस्तूयताम् इति। गंगोत्री शुक्ला महोदय। सर्वेभ्यो नमो नमः। गंगोत्री शुक्ला, चित्रकूट निवसामि। महामहनीय मेधाविन् तदीयं स्वागतं
कुर्मः महामहनीयमेधाविन् तदीयं स्वागतं कुर्मः गुरोर्गिर्वाणभाषायां तदीयं स्वागतं कुर्मः दिनं नो धन्यतं एतत् इयं मङ्गलमयी वेला दिनं नो धन्यतं एतत् इयं मङ्गलमयी वेला वयं यद्बालकायेते त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् तदीयं स्वागतं कुर्मः न काचित् भावना भक्तिः न काचित् साधनासक्तिः परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् तदीयं स्वागतं कुर्मः किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदैवैकं किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदैवैकं न बाला विस्मृतिं नेया तदीयं स्वागतं कुर्मः महामहनीयमेधाविन् तदीयं स्वागतं कुर्मः न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं न पुष्पं चन्दनं श्रीमन् तदीयं स्वागतं कुर्मः महामहनीयमेधाविन् तदीयं स्वागतं कुर्मः महामहनीयमेधाविन् तदीयं स्वागतं कुर्मः। धन्यवादः महोदय। अस्तु सर्वेभ्यो नमो नमः। गीतेन सर्वान् सत्कृतवती अनुरञ्जितवती गङ्गोत्र्यै अमुष्यै गीतगानप्रवीणाय सादरं धन्यवादं करोमि। एकं निवेदनमपि अस्ति, यदि कोऽपि प्रस्तुति स्वस्य ददातु चेत् स्वस्य वीडियो अवश्यमेव उद्घाटयन्तु। धन्यवादाः। स्वागतगीतस्य परम् अधुना अस्माकं योजनायाः विवरणं संक्षेपेण ज्ञापयिष्यन्ति संयोजकाः धीरज मैथाणी महोदया। धीमन्तो आचार्याः इमे समन्वयकानां शिक्षकाणाम् अस्माकं नेतृत्वं विधाय ऑनलाइन ऑफलाइन योजने सञ्चलन्ति संस्कृतपत्रकारितायां कृतभूरि परिश्रमाः सन्ति। तान् अहं निवेदये कृपया कार्यक्रमस्य पृष्ठभूमिं प्रकटयन्तु। श्रीमते धीरज मैथाणी महोदय। वन्दे संस्कृतमातरम्। अद्य महदिदं हर्षास्पदं यत् उत्तरप्रदेश संस्कृतसंस्थानेन सञ्चालितायाः गृहे गृहे संस्कृतम् इत्यस्याः योजनायाः अगस्त मासीयं समापनं सत्रमिदं समायोज्यते। सत्रेऽस्मिन् मुख्यातिथित्वेन समागताः श्री गुरुरामराय लक्ष्मण संस्कृत महाविद्यालयस्य प्राचार्यचरणाः, गोसेवापरायणाः, गो क्रान्तिमञ्चस्य राष्ट्रीयप्रवक्तारः, अहर्निशं गोसेवानिमित्तं चिन्तनशीलाः उत्तराखण्ड विद्वत्सभायाः समादरणीयाः संरक्षकाः
उत्तराखण्ड संस्कृत शिक्षक संघस्य अध्यक्षाः संस्कृत भारती देहरादूनस्य जनपद अध्यक्षाश्च अस्मिन् मध्ये अद्य मुख्यातिथिरूपेण समागताः वर्तन्ते। श्रीमताम् अहं स्वपरतया अभिनन्दनं व्याहृत्य धन्यतां तावद् अनुभवामि। अथ च ये विशिष्टातिथिरूपेण अस्मिन् मध्ये अद्य विद्यमानाः सन्ति आभाषिकमाध्यमेन, ते उत्तराखण्ड विद्वत् सभायाः अध्यक्षचराः श्रीमद्भागवत महापुराणं, ज्योतिषं, धर्मशास्त्रम् इत्यादि प्रभृतिषु शास्त्रेषु कृतभूरि परिश्रमाः, तत्र श्रीमन्दो धीमन्तः आचार्याः विजेन्द्र प्रसाद ममगाई महाभागाः। अथ च अस्माकम् इयं योजना येषां प्रेरणया सञ्चलति तादृशाः मान्यमान्याः निदेशकाः श्रीमन्तः विनय श्रीवास्तव महोदयाः, योजनायाः संरक्षकाः प्रबल प्रशासनिकाः श्रीमन्तो दिनेश कुमार मिश्र महोदयाः, योजनायाः अस्याः प्रभारिणः प्रधान सहायकाः, सर्वदैव योजना कथं सुन्दरतया प्रचलेत् तदर्थं निरन्तरं चिन्तनशीलाः श्री भगवान सिंह चौहान वर्याः अस्याः गृहे गृहे संस्कृतमिति योजनायाः प्रदेश समन्वयकाः। अथ च अस्माकम् अस्य सत्रस्य परिकल्पकाः स्वागत भाषणं ये विहितं ते दिव्यरंजन महाभागाः सत्रस्य समग्रान् अपि व्यक्ति संसाधकान् एकत्रीकृत्य सत्रस्य संचालने महान् कश्चन यत्नः विहितः यया तादृशी राधा शर्मा महोदय। सत्रस्य संचालिका नीलाक्षी महाभागे, अन्ये ये अत्र सहभागितां निर्वक्ष्यन्ति ते सर्वेपि भवन्तः शिक्षकाः शिक्षार्थिनश्च। उत्तर प्रदेश संस्कृत संस्थानस्य स्थापनायाः अनन्तरं डॉक्टर वासुदेव शास्त्री महोदयेन प्रप्रथमम् उत्तर प्रदेश संस्कृत संस्थाने एकं मासिकं संस्कृत संभाषणं शिबिरं प्रचालितम्। तदुत्तरं शनैः शनैः निश्चिते अन्तराले बहूनि शिबिराणि उत्तर प्रदेश संस्कृत संस्थानेन सञ्चालितानि। एतान्येव शिबिराणि अग्रे गत्वा सरल संस्कृत संभाषण शिबिर योजना माध्यमेन संस्थानेन अखिलस्य प्रदेशस्य विविधेषु जनपदेषु सञ्चालितानि। अनन्तरम् अस्याः योजनायाः एव अन्तर्गतम् उत्तर प्रदेश 75 जनपदेषु 70 डाइट जनपदानाम् अन्तर्गतं 70 डाइट केन्द्रेष्वपि शिक्षकाणां प्रशिक्षणं तत्र जातम्। पुनः इयमेव योजना ऑनलाइन माध्यमेन कोरोना कालात् 2020 तमात् वर्षात् समारब्धा। अनन्तरम् अस्माकं ये मान्याः निदेशकाः विद्यन्ते अतीव विनम्राः विनय श्रीवास्तव महाभागाः, तेषामेव तत्र प्रयत्नेन गृहे गृहे संस्कृतमिति योजनायाः सृष्टिरभवत्। पुनः अस्याः योजनायाः अन्तर्गतं प्रतिमासं 2023 तमात् वर्षात् 12 दिवसीयानां सरल संस्कृत संभाषण शिबिर कक्षाणां सञ्चालनं भवति। तत्तत् जनपदेषु यानि केन्द्राणि अस्माकं सन्ति, ये तत्र शिक्षकाः उपलभ्यन्ते तेषां द्वारा इयं योजना निरन्तरं प्रचाल्यमाना विद्यते। योजनायाः प्रभावः एतादृशः अस्ति, ये शिक्षार्थिनः अस्माकम् अस्यां योजनायां पठन्ति पुनः तेषामेव चयनं जनपदस्तरे, मण्डलस्तरे, प्रादेशिकस्तरे च भूत्वा पुनः ते एव अस्माकं शिक्षकरूपेण कार्यं कुर्वन्ति। योजना इयं सदैव यशस्विनी भवतु
इति भगवन्तं विघ्नविनायकं गणेशं विनिवेद्य अद्यतनसत्रस्य यौ संस्कृतविद्वांसौ अत्र समुपस्थितौ स्तः तयोः मार्गदर्शनं पाथेयरूपेण स्वीकृत्य पुनश्च अस्यां योजनायां किं नूतनं कर्तुम् अस्माभिः प्रयतितुं शक्यते तद् वयं नूनमेव करिष्यामः। पुनरेकवारं तत्र विद्वद्द्वयस्यापि अभिनन्दनं विधाय तयोः चरणेषु प्रणिपत्य अहं तावत् पुनरेकवारं सर्वानपि अभिनन्द्य विरमामि। जयतु संस्कृतं, जयतु भारतम्। एकेनापि हि शूरेण पादाक्रान्तं महितलं क्रियते भास्करेणेव परिस्फुरित तेजसा। कार्यक्रमस्य सम्यक्तया परिचयं कारयितृभ्यः श्रीमन्तं धीरज मेथाणी महोदयेभ्यः धन्यवादं विज्ञापयामि। भूरिशः धन्यवादः महोदय। जानाति विविधाः भाषाः, जानाति विविधाः कलाः, आत्मानं यो न जानाति, यो न जानाति संस्कृतम्। अधुना सरल संस्कृत शिक्षण कक्षाणां लाभानुभवं मंजुलता चौहान महोदय प्रकाशयिष्यति। अनुभवेन मार्गदर्शनं प्रथमं अधुना अनुभवं शृणुमः मंजुलते महोदय। सर्वेभ्यो नमो नमः। अहं लखनऊ जनपदतः मंजुलता चौहान अस्मि। उत्तर प्रदेश संस्कृत संस्थान द्वारा संचालित गृहे गृहे संस्कृतम् इति योजना अंतर्गते अहम् एकं केन्द्रे गतवती। तत्र प्रधानाचार्या महोदया उक्तवती मम विद्यालये तु संस्कृत विषय नास्ति, तर्हि छात्रापि संस्कृतं न जानाति। महोदया किमर्थं पाठयति, किं न पाठयति अहं न जानामि। तर्हि अहं वदामि महोदया एकवारम् अवसरं ददातु। महोदया उक्तवती अहं तु कक्षायाः अवसरं ददामि, परन्तु 1-2 दिनं परिणामः पश्यामि। यदि छात्राः सन्तुष्टाः भविष्यति तर्हि अहम् अग्रे कक्षायाः आदेशं ददामि। कक्षा तो सम्यक् रूपेण चलति। प्रधानाचार्या महोदया तृतीयदिनम् उक्तवती संस्कृतं तो बहु सरलम् अस्ति, अहम् अद्य जानामि। महोदया अत्र अग्रिमसत्रे पुनः पाठयतु। प्रधानाचार्यः प्रभावितः जाता। सा उक्तवती मम विद्यालये संस्कृत विषय नास्ति, परन्तु अहम् अग्रिमसत्रे संस्कृत विषय अनिवार्यरूपेण करिष्यामि। धन्यवादः। धन्यवादाः मंजुलता महोदये। अधुना प्रतिभा प्रदर्शनस्य भागः भविष्यति। एतदर्थम् अहं प्राञ्जल महोदयां निवेदयामि यत् अन्नु नामकः एकः शिक्षार्थिनः अस्ति, सः स्वस्य प्रतिभां दर्शयति। कृपया आगच्छतु। प्राञ्जल महोदय। नमो नमः। मम नाम अनु अस्ति। उपनेत्रम् अस्ति, शोधनी अस्ति, छुरिका अस्ति, आसनः अस्ति, दन्तकूर्चः अस्ति, दर्पणः अस्ति, स्नानपेटकम् अस्ति, वस्त्रपेटकम् अस्ति, स्नानपेटकम् अस्ति, कङ्कणम् अस्ति, कंकृतम् अस्ति, लेखनी अस्ति, अंकिनी अस्ति, प्रवेशिका अस्ति,
तालः अस्ति, चषकः अस्ति, गोलदीपः अस्ति, तण्डुकः अस्ति, प्रदीपः अस्ति, पुष्पमस्ति, कूपी अस्ति, कूपी अस्ति, द्रोणी अस्ति, कूपी अस्ति। धन्यवादः। हस्तम् अतः अस्मिन् मध्ये अधुना उत्तराखण्ड विद्वत्सभायाः अध्यक्षचराः श्रीमन्त आचार्याः विजेन्द्र प्रसाद मंगाई महोदयाः समागताः सन्ति विशिष्टातिथिरूपेण। महोदया उत्तराखण्ड विद्वत्सभायाः अध्यक्षीय कार्यकाले संस्कृत विषये अत्यन्तम् अवधानं विधाय न केवलं देहरादूने अपि तु हरिद्वारे, ऋषिकेशे, पौड़ी जनपदे, रुद्रप्रयागे ये संस्कृत विद्यालया आसन् तत्र तत्र वस्त्रादीनाम् अपेक्षित वस्तूनां वितरणं विधाय अस्माकं संस्कृत भारती द्वारा समायोजिते अखिल भारतीय सम्मेलने अथ च देहरादूने ये कार्यक्रमाः आयोज्यन्ते तत्र तत्र सहयोगं विधाय संस्कृतानुरागम् अत्र प्रकटितवान्। अद्य अस्माकं सौभाग्यमस्ति यद् वयं महोदयस्य सान्निध्यम् अद्य प्राप्स्यामः। अहं सादरं तावद् अस्य कार्यक्रमस्य विशिष्टातिथिरूपेण समागतम् आचार्यं श्रीमन्तं विजेन्द्र प्रसाद मंगाई महोदयं सादरम् अनुरुन्धे कृपया अस्माकं मार्गदर्शनं विधाय अस्मान् सर्वान् अपि सनाथयन्तु। श्रीमन्त विजेन्द्र प्रसाद मंगाई महोदय। कैलास महोदय विजेन्द्र महोदय से कारयतु। महोदय म्यूट अस्ति भवतः, म्यूट अनम्यूट करेण्। स्वागतम स्वागतम जी नमो नमः। उत्तर प्रदेश संस्कृत संस्थान लखनऊ द्वारा संचालिते गृहे गृहे संस्कृतम इति योजनायाः अंतर्गते आयोजिते संपन्न कार्यक्रमस्य अस्मिन् सत्रे विराजमानः अस्य सत्रस्य प्रेरणादातारः संस्थानस्य मान्यः निदेशकवर्यः समग्र उत्तर प्रदेशे शासन स्तरीय समर्थेन संस्कृतस्य ध्वजः उत्तोलकः श्रीमन्तः अतीव विनम्रः विनय श्रीवास्तव महोदयः अतिथिरूपेण विशिष्ट अतिथिरूपेण समासीनः गोसेवप्रायणः गोक्रान्तिमञ्चस्य राष्ट्रीय वक्तारः विद्वत्सभायाः संरक्षकः श्री गुरुराम राय लक्ष्मण संस्कृत महाविद्यालयस्य प्राचार्यः संस्कृत भारती देहरादूनस्य जनपदाध्यक्षः संस्कृत विद्वांसः डॉक्टर रामभूषण बिजलान वर्यः प्रशासनिकः श्रीमन्तः दिनेश कुमार मिश्रः संस्कृत विद्वांसः संस्कृत जगते आनंददायकः जगदानंद झा महोदया योजना प्रभारिणः प्रधान सहायकः प्रतिदिनं संस्कृतया चिंतनशीलः श्री भगवान सिंह चौहान महोदयः प्रशिक्षण प्रमुखः सुदिष्ट मिश्रः देहरादूनस्य संस्कृत भारतीया संपर्क प्रमुखः प्रशिक्षण समन्वयकः धीरज मैठाणी वर्यः योजनायाः समन्वयकः अनिल गौतमः परिकल्पको दिव्यरंजन राधा शर्मा इति एतोः संस्कृत समार्धकोः कुशलतया सत्र संचालिके नीलाक्षी महोदये संस्थानस्य सर्वे शिक्षकाः संस्कृत मातु सेवकाः प्रिय शिक्षार्थिनः सहभागिनः समुपस्थिताः भ्रात्रारोः भगिन्यः संस्कृत
प्रेमणस्य अहम सर्वान् अभिनन्दयामि नन्दामि। मम मनः अपूर्वेण हर्षेण आन्दोलितम् अस्ति यत् अद्य अस्मिन् सत्रे गृहे गृहे संस्कृतम् इति महायोजनायां वक्तुम् अवसरं लब्धः। गोसेवापरायण विद्वान् महाभागाः अत्र सन्ति। गोसेवायाः महत्त्वं भारतीयसंस्कृते मूलं धर्मं प्रतिष्ठम् अस्ति। धर्मस्य आधारभूतः गो अद्यापि भारतीय जीवनस्य प्राणशक्ति इव अस्ति। गो केवल दुग्धाप्रधा न अपितु कामधेनु स्वरूपिणी अस्माकम् अन्नम् औषधयं संस्कृतम् अर्थं च सर्वं ददाति। वेदेषु घोषितम् अस्ति गावो विश्वस्य मातरः। अतः गोसेवा न केवलं धार्मिक कार्यः अपितु पर्यावरण संरक्षणस्य आरोग्यस्य ग्राम विकासस्य च मूलभूतम्। अद्यतने काले गोक्रांति मंचस्य इत्यादि संस्थाः गो संरक्षणाय गो विज्ञान प्रचाराय अतिशयमेकतया कार्य कुर्वन्ति। यानि शास्त्राणि एतद् प्रतिपादयन्ति तानि संस्कृतेन उपनिबन्धनानि। संस्कृतं विश्वस्तरे समुन्नेतुं संस्कृत भारती संगठनस्य भूमिका यतः सर्वे वयं जानामि। संस्कृत भारती संपूर्ण भारतवर्षे एव न अपितु विदेशिकेषु देशेष्वपि संस्कृत प्रचाराय नूतनं नवचेतनानां च संचारयन्ति। अतः संगठनं केवलं संस्कृत शिक्षणाय कार्यं न करोति अपितु संस्कृतस्य व्यवहारिक रूपं जनजीवने स्थापयति। गृहद्वारात् आरभ्य सामाजिक जीवन पर्यन्तं संस्कृत वाणी गुञ्जयति इति तेषां लक्ष्यं दृश्यते। अद्यापि विविधेषु प्रान्तेषु संस्कृत भारती द्वारा संवाद शिबिराणि बाल शिक्षण कक्षाः गीताः मंडली च सफलतया प्रवर्तन्ते। एवं योजनेन संस्कृतं संवाद भाषा इति जीवति। एतस्मिन्नेव कर्मे उत्तर प्रदेशस्य संस्कृत संस्थानस्य योगदानम् स्वस्य स्थापनात् अद्यावधि पर्यन्तम् अस्माभिः अनुभूतं दृष्टं श्रुतं लक्षितं चास्ति यत् उत्तर प्रदेश संस्कृत संस्थानं लखनऊ संस्कृत भाषाया प्रचार प्रसाराय अत्यन्तं प्रेरणादायी कार्यं करोति। सरल संस्कृत शिक्षण कक्षाया गृहे गृहे संस्कृतं योजना संस्कृत सिविल परीक्षायाः आयोजनं विविधा संस्कृत कार्यशालाः संस्कृत प्रतिभान्वेषण च एतेषां माध्यमेन संस्थानं संस्कृतं जनस्य जीवनधाराः इव स्थापयति। उत्तराखण्डेपि संस्कृत कार्ये यदि उत्तर प्रदेशे संस्थानं सक्रियं तर्हि उत्तराखण्ड राज्ये संस्कृत स्वमेव जीवन भाषा इव दृश्यते। राज्ये विद्यालयेभ्यः विश्वविद्यालयपर्यन्तं संस्कृतस्य अध्ययनस्य अनिवार्यतया प्रवर्तते। संस्कृत भारती देहरादून उत्तराखंड विद्वत्सभा गुरुकुल संस्थानानि तथा शंकराचार्य पीठस्य प्रेरणया एते सर्वे मिलित्वा उत्तराखंड संस्कृतं सामाजिक जीवनस्य केन्द्रभागे स्थापयन्ति। अतः मम दृढ़ विश्वासं गोसेवा संस्कृत संवर्धनं संस्थानां समन्वय संस्कृत भारती संगठनस्य अखंड प्रयत्न च एतेषां समुच्चयेन एव संस्कृत पुनः राष्ट्रस्य प्राणशक्ति इव उद्भासते। आयोजकेभ्यः हृदयेन आभारं वितीर्य अतः कथनं समाप्ति इत्यर्थे नयामि। संस्कृतं जीवतु संस्कृत धर्मं जीवतु गो रक्षताम् इव भारत भूमि पुनः विश्वगुरुं मवाप्नुयात्। हरि ओम। संस्कृत मम जीवनम संस्कृत मम प्राणम संस्कृत मम संस्कारम धन्यवादम नमामि।
राष्ट्रसेवन कार्यमेतत् देवपूजन कार्यमेव संस्कृताय हि कार्यकरणं नित्यजीवन भाग्यभूतम् भवद्भ्यः प्राणिपातं विधाय धन्यताम् आविष्क्रियते भवदीयं मार्गदर्शनं पाथेयरूपेण वयं स्वीकुर्मः एतस्मात् परम् अग्रे वयम् अतिथिवर्याः अस्माकं कार्यक्रमस्य शोभां वर्धयन्ति अतः अधुना वयं विशिष्ट अतिथयः ये सन्ति डॉक्टर रामभूषण विजयवाड़ाः वर्याः प्राचार्याः श्रीलक्ष्मण संस्कृत महाविद्यालयः देहरादूनतः तो तान् प्राचार्यचरणान् गोसेवापरायणान् जनपदाध्यक्षान् संस्कृतविदुषः प्रार्थये आशीर्वचनं प्रदाय अभिषिञ्च्यताम् इति श्रीमन् रामभूषण विजयवाड़ा महोदय। हरि ओम नमो नमः। श्रूयतां सर्वे? ओम ओम श्रूयते। अभिनंदनम्। अस्तुत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराज पूर्वापरोतो यनिधि वगाय स्थितः पृथिव्यामिव मानदण्डः ध्येयं सदा परिभवग्नमभीष्टदोहम् तीर्थास्पदं शिवविरिञ्चिनुतं शरण्यम् विरत्यार्तिहं प्रणतपालभवाब्धिपूतम् वन्दे महापुरुष ते चरणारविन्दम् वन्दे महापुरुष ते चरणारविन्दम् चतुर्भुजां त्रिनयनां शुद्धस्फटिकसन्निभां ध्यायेऽहं मकरारूढां शुद्धवस्त्रां शुचिस्मितां। नमो नमः। उत्तर प्रदेश संस्कृत संस्थान लखनऊ द्वारा समायोजिते अधिसत्रे विराजमानः अस्य सत्रस्य प्रेरकाः संस्थानस्याः मान्याः निदेशक महोदयाः प्रदेशे प्रशासन स्तरे संस्कृत ध्वजवाहकाः श्रीमन्तः विनय श्रीवास्तव महाभागाः विशिष्टातिथिरूपेण समासीनाः विद्वत्सभायाः पूर्वाध्यक्षः संस्कृत भारती देहरादूनस्य संयोगिनः संस्कृत विद्वांसः पौरोहित्य कर्मकांड क्षेत्रे अपि अग्रणीयः भूमिका निर्वहन्ति। आचार्यवर्यः विजेन्द्र प्रसाद ममगाई वर्यः प्रबल प्रशासनिकः श्रीमन्तो दिनेश कुमार मिश्र वर्यः संस्कृत विचरणाः विद्वन्मान्याः जगदानंद झा इति नामधेयाः योजना प्रभारिणः प्रधान सहायकः प्रतिदिनं योजना विषये चिंतनशीलाः श्री भगवान सिंह चौहान महोदयाः प्रशिक्षण प्रमुखः सुदिष्ट मिश्र महोदयः प्रशिक्षण समन्वयकाः संस्कृतस्य प्रति अहर्निश चिंतनशीलाः अस्माकं पूर्व छात्राः संस्कृतस्य गौरवः आचार्य धीरज मैठाणी वर्यः योजनायाः समन्वयकाः अग्निगौतमाः परिकल्पकोः दिव्यरंजनः राधा शर्मा इति एतौ संस्कृतज्ञौ सत्र संचालिके प्रखर संस्कृत वक्ताराः नीलाक्षी महोदयेः संस्थानस्य सर्वे शिक्षकाः संस्कृत मातुः सेवकाः फलके दृश्यामि मम ज्येष्ठ भ्रातरः हल्द्वानी मध्ये संस्कृत महाविद्यालये प्राचार्यचरः
अस्माकं उत्तराखंड संस्कृत विद्यालय शिक्षक संघस्य प्रदेश महामंत्री चरः संस्कृतज्ञः अतीव सरलः विद्वांसः डॉक्टर नवीन चंद्र जोशी महाभागः। प्रिया शिक्षार्थिनः भ्रातरौ भगिन्यः संस्कृत प्रेमिणश्च अहं हृदयतः सहर्षं नमो वाचं प्रकटयामि। अद्य महद सौभाग्यम् अस्ति कि गेहे गेहे संस्कृतम् इत्यस्य महनीय कार्यक्रमः जगद्गुरु भगवत्पाद शंकराचार्यस्य अनुग्रहेण श्री बद्रीनारायणस्य कृपा प्रसादेन अद्य अस्माकं योजनाः गेहे गेहे संस्कृतम् इत्यस्य महनीयाः कार्यक्रमः मंगलमयतया परावर्तते। जगद्गुरुः शंकराचार्याणां सनातन धर्मस्य संरक्षणाय संस्कृतस्य प्रचाराय प्रसाराय च यत् अमूल्यं योगदानं भारतस्य हृदय प्रदेशे सर्वत्र अनुभूयते बद्रीनाथ धाम्नि तेषां परंपरा अद्यापि सनातन संस्कृते अखंड दीपवत् प्रकाशं वितरति। एवं गुरु परंपरायाः आशीर्वादेन भवन्तः सर्वे जानन्त्येव भगवतः बद्रीनाथ विष्णु च करुणया अद्यतन सत्रम् अधिकं सिद्धिदं फलप्रदं च भविष्यति इति मम दृढ़ आस्था। जगद्गुरुः आदि शंकराचार्यः अष्टम शताब्द्याः भारतीय संस्कृते अमर प्रदीपः सनातन धर्मस्य प्रखर रक्षकः च आसीत्। तेन केवलम् अद्वैत वेदान्तस्य गूढतत्त्वं प्रकाशितमेव न अपितु संस्कृत भाषाया माध्यमेन तत् समग्रं भारतं व्याप्य प्रसाराय च प्रचारितम्। संस्कृतं शंकराचार्यस्य तत्व प्रसाराय सर्वोत्कृष्टं साधनम् अभूत्। भगवतः शंकरस्य भाषत्रयं सर्वे जानन्त्येव। भाषत्रयं लिखितं ब्रह्मसूत्र भाष्यम् उपनिषद भाष्यं गीता भाष्यं च अद्यापि वेदांत दर्शनस्य आधारशिला इव स्थितं। तस्य प्रत्येकं ग्रन्थः संस्कृत भाषायामेव रचितः सर्वे जानन्ति। येन तस्य तात्विकं चिन्तनं केवलं भारतस्य सीमायां निबद्धं न भवति अपितु सम्पूर्णे विश्वेस्मिन् प्रति प्रकाशते। केवलं दार्शनिक ग्रन्था न शंकराचार्येण अनेकानि स्तोत्र रत्नानि अपि संस्कृतेन एव कल्याण मंत्राणि एव पणितानि यथा भज गोविंदम सौंदर्य लहरी शिवानंद लहरी कनकधारा स्तोत्रम इत्यादीनि बहूनि स्तोत्राणि सन्ति। एतेषु स्तोत्रेषु संस्कृतस्य मधुरता लावण्यता सौंदर्यता छन्दः तत्त्वज्ञानं च त्रिविधं सौंदर्यं संयोजितं दृश्यते। संस्कृत भाषा शंकराचार्यस्य कृते न केवलं वाणी आसीत् अपितु धर्म संरक्षणाय एकम् अस्त्रं संस्कृते एकं सूत्रं राष्ट्र जीवनस्य प्राणशक्ति च आसीत्। यदि संस्कृतं न स्यात् तर्हि शंकराचार्यस्य अद्वैत वेदान्तः जनमानसेषु एकम् एवं विधः प्रभावी न भवेत्। अतः वयं वदामः शंकराचार्यः संस्कृतं जीवनम् इव आचष्टः संस्कृतं च शंकराचार्येण अमरीकृतम्। तयोः सम्बन्धः परस्पर पूरकः सनातन धर्मस्य चिरस्थायी आधारा इति। भारत भूमे उत्तर दिशि हिमालय शिखरेषु विराजते यद् अहं मंगलाचरणं करणीयम्
अस्तुत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वा परो तोय निधि वगाय स्थित पृथिव्यामिव मानदंडः। भारत भूमि उत्तर दिशि हिमालय शिखरेषु महिमा विराजते महाकवि कालिदासस्य ग्रंथेषु। बद्रीनाथ धाम यद न केवलं भगवत धाम अपितु ज्ञान गंगायाः स्रोतः अपि अस्ति। अस्मात् पावनात् बद्रिकाश्रमात् एव अद्यापि वेदानाम् उपनिषदानां पुराणानां च दिव्य ध्वनि जगतः अंतःकरणं स्पन्दयति। भारतीय संस्कृतेषु प्रथम विश्वविद्यालयेषु यद कुत्र अस्ति तद बद्रीनाथ धामेषु अस्ति। बद्रीनाथस्य समीपे माणाग्रामे स्थितान् व्यासगुहानां सर्वे जानन्ति। एकस्मिन् बृहद् विश्वविद्यालये भारतीय ज्ञान विज्ञान परम्पराया संलग्नः स्युः सर्वे जानन्ति। अत्रैव भगवान् वेदव्यासः दिव्य प्रेरणायाः भगवन्तं विघ्न नाशकं गणेशं लेखनकर्तारं कृत्वा अमर ग्रन्थानां प्रणयनं कृतवान्। महाभारतं पुराणानि इति एते सर्वे संस्कृत भाषायामेव तत्र रचिताः। येन भारतीय संस्कृते आधारशिला दृढतया स्थापितं जातं। भगवान् गणेशः तत्र व्यासस्य आदेशेन लेखन निमित्तम् उपविष्टः। तदा गणेशः अवोचत् यावद् निरन्तरं श्रूयते तावदेव लेखनं विधास्यते। यदि मध्ये विरामो भवति तर्हि मध्ये लेखनं पिहितं भविष्यति। ततः वेदव्यासः अपि अनुबन्धं स्थापितवान्। मम श्लोकान् अवगत्यः एव भवान् लिखेत। एषः प्रसङ्गः दर्शयति यत् संस्कृत भाषा केवलं वाणी न अपितु ज्ञानस्य शुद्धतमा काचित् वाहिनी आसीत्। अतः बद्रिकाश्रमः व्यासगुहा च संस्कृतस्य दिव्य जनन स्थानम् एव गण्यते। यत्र देव ऋषिभिः पणितम् अमृत स्वरूपं साहित्यं संस्कृत वाणी मार्गेण संपूर्ण मानव जातिम् अवलोकयति। अद्यतन कार्यक्रमः मम मनसि अपूर्वं हर्षं जनयति। गेहे गेहे संस्कृतम् इति योजना वास्तवमेव भारतीय संस्कृते प्राण शक्तिरेव अस्ति। यदा धीरजेन धीमता सूचितः तदा आरभ्य मनः मे प्रफुल्लितम्। संस्कृत भाषा केवलं ग्रंथालयेषु निबद्धा न भवेत् अपितु के प्रत्येकं गृहं, प्रत्येकं परिवारं, प्रत्येकं जनं, प्रत्येकं मस्तिष्कं, प्रत्येकं मनसि च संस्कृत ध्वनि स्पन्दयतु शक्नुयात्। तदर्थं मान्य निदेशकानाम् एतद् चिन्तनम् अत्यन्तमेव प्रासंगिकं स्तुत्यं च वर्तते। संस्कृतं न केवलं भाषा अपितु भारतीय संस्कृतेर आत्मा। यत्र धर्मः योगाः वेदाः पुराणानि दर्शनानि सर्वम् अपि एतत् संस्कृते एव स्रोतः दृश्यते। यदि संस्कृतं वयं त्यजेमः तर्हि अस्माकम् इतिहासः आचारः विचारः च धूमायमानः स्यात्। अतः संस्कृतस्य संरक्षणं केवलं विद्वज्जनानां कार्यं न केवलं निदेशक महोदयस्य कार्यं न केवलं प्रशिक्षण प्रमुखस्य कार्यं न केवलं समन्वयकस्य कार्यम् अपितु अस्माकं सर्वेषाम् अपि शिक्षकाणां परमं दायित्वम् अस्ति। शिक्षार्थिनां दायित्वम् अस्ति। परिणामतः राष्ट्रस्य सर्वेषां जनानाम् उत्तरदायित्वं भविष्यति।
अतः अस्माकं पक्षतः लोपा न स्युः गेहे गेहे संस्कृतम्। योजनायाः अस्याः नाम्नः एव स्पष्टं भवति गेहे गेहे संस्कृतम्। गृहे गृहे संस्कृतं यत्र माता पितरो स्वसन्तत्या सह संस्कृत संवादं कुर्वन्ति, यत्र दम्पती अपि संस्कृतेन परस्परं वार्तालापं कुरुतः, तत्र संस्कृतं केवलं भाषा न अपितु जीवन शैली भवति, जीवनस्य अभिन्नः भागः भवति। उदाहरणतया गुरुद्वारे वदामः स्वागतम्, गृहद्वारे वदामः स्वागतम्, प्रातः काले बालकेभ्यः वदामः स्वागतम्, सुप्रभातं, संध्या काले शुभ संध्या, निद्रा काले शुभ रात्रि, यानि वाक्यानि सर्वे जनाः वदन्ति। एतेन बाला स्वयमेव संस्कृतस्य सहजतया संपर्के आगत्य भाषाया सहज ज्ञानं लभन्ते। युवशक्ते आवाहनम् अत्र अपेक्षितम्। अद्यतन युवा यदि संस्कृतं शृणोति तर्हि तस्य बुद्धौ स्वाभाविकं गौरवं जन्यते। संस्कृतम् अध्ययनस्य विषयः न अपितु व्यक्तित्व निर्माणस्य आधारः। युवा शक्ति एव संस्कृतस्य प्राणाः, संस्कृतं च युवा शक्ते प्राणाः। संस्कृतस्य वैश्विक प्रसारः जगति दृश्यते। अद्यापि विश्वस्मिन् अपि विश्वे अनेके विश्वविद्यालयाः संस्कृतं शोध विषयत्वेन स्वीकुर्वन्ति। जर्मनी, अमेरिका, जापान, रूस इत्येषु देशेषु च संस्कृतं पठनं च चालयति। यदि विदेशेषु जना अस्माकं भाषाया मूल्यं जानन्ति तर्हि अस्माकं कर्तव्यं भवति स्वभाषायां स्वसंस्कृते गर्वम् अनुभवेमः। अतः अहं सर्वान् विनयपूर्वकं निवेदयामि यद् संस्कृतं केवलं शास्त्रेषु पाठ्यं न भवेत् अपितु व्यवहार भाषा रूपेण गृहाणां, विद्यालयानां, महाविद्यालयानां, विश्वविद्यालयानां, समाजस्य च प्रतिक्षेत्रम् उज्ज्वलताम् आवाहयेत्। अस्य योजनायाः माध्यमेन संस्कृतं पुनः भारतस्य जीवनधारा भवतु इत्यहम् आशां करोमि। संस्थानस्य आभाषिक पटल माध्यमेन योजनायाः अपि अतीव यशस्विनी विद्यते। जनाः लाभान्विताः भवन्ति। अधुना न अधिकम् उक्त्वा धन्यवादान् वदामि अहं आयोजकेभ्यः, विद्वज्जनेभ्यः, संस्कृत प्रेमिभ्यः, संस्थान परिवाराय च हृदयेन आभारं प्रकटयामि। नमो नमः, धन्यवादः, प्रणमामि। यथा चित्तं तथा वाचो, यथा वाचस् तथा क्रिया, चित्ते याची क्रियायाञ्च साधूनाम् एकरूपता। अत्यन्तं सारगर्भित्वचोभिः अतीव वैदुष्यपूर्णम् उद्बोधनं भवदीयम् अकर्ण्यं वयं सर्वे भवद्भिः सनाथिताः। प्रणिपातं विधाय धन्यतां निवेदये। अग्रे अपि समये समये लब्धे अवश्यं समागम्यताम् आशीर्वादं प्रदातुम् इति अहम् अनुरुन्धे। एतस्मात् परम् अतिथीनां स्वागतं यथावत् कृतम्। अधुना समापनसमये सर्वेषां कृते कृतज्ञता वक्तव्या। अतः धन्यवाद ज्ञापनं करिष्यन्ति अनिल गौतम महोदय महाभागाः। एषः महोदयः गृहे गृहे संस्कृतम् इति योजनायाः समन्वयको विद्यते। श्रीमतो निर्देशने अखिले प्रदेशे तज्जनपदेषु विभिन्नानि केन्द्राणि प्रतिमासं सञ्चलन्ति। तं समन्वयकम् अनिल गौतम महाभागम् अहं सादरं निवेदये।
कृपया धन्यवाद ज्ञापयितुम्। वंदे संस्कृत मातरम। प्रातः स्मरणीया बीड़ापाड़ी सरस्वती नत्वा उत्तर प्रदेश संस्कृत संस्थानेन आयोजितस्य गृहे गृहे संस्कृतं योजनायाः सरल संस्कृत भाषा शिक्षण कक्षाणां समापन सत्रे अस्मिन् सर्वेषां समागतानाम् अतिथिवर्याणां हृदयेन स्वपक्षतः अथ च संस्थान पक्षतः स्वागतम् अभिनन्दनं च अभिविनज्मि। वयं जानीमः यत् विश्वस्मिन् बह्व्याः भाषाः अधुना विलसन्ति, परन्तु निखिले राष्ट्रे या भाषा एकतायाः अखण्डतायाः प्रतीक स्वरूपा सा भाषा संस्कृत भाषा वर्तते विद्यते च। संस्थानस्य महत् प्रयत्नेन भाषा एषा प्रतिपदं प्रतिक्षणं यशो भूषिता भवति। संस्कृत भाषायाम् अस्माकं संस्कृतिः संस्कारश्च विद्यमानाः सन्ति। अस्याः भाषायाः प्रचाराय प्रसाराय संवर्धनाय च विविधाः योजनाः संस्थानेन प्रकल्पिताः, यथा संस्कृत भाषा शिक्षण योजना, अस्यां योजनायां प्रकल्पद्वयं वर्तते। प्रथमम् अस्ति ऑनलाइन भाषा सरल संस्कृत भाषा शिक्षण योजना, द्वितीयम् अस्ति गृहे गृहे संस्कृतं योजना। अन्य च सिविल सेवा योजना, योग प्रशिक्षण योजना, पौरोहित्य प्रशिक्षण योजना, पुस्तक अनुदान योजना। ये ताः योजनाः संस्थान पक्षतः इदानीं संचलिताः सन्ति। तासु योजनासु गृहे गृहे संस्कृतं योजना एका विशिष्टा योजना इति वयं वक्तुं शक्यते। अस्य सत्रस्य द्वितीय चक्रस्य अद्य समापनमस्ति। चक्रे अस्मिन् 53 प्रशिक्षकैः उत्तर प्रदेशस्य विभिन्नेषु जनपदेषु एषा कक्षा संचालिता। अधुना संस्कृत भाषायाः रक्षण तत्पराः सत्रे अस्मिन् विराजन्ते कृतभूरि परिश्रमाः ऋषितुल्यः उत्तर प्रदेश संस्कृत संस्थानस्य निदेशकवर्याः यैः संस्कृतस्य विकासे विभिन्नाः योजनाः प्रकल्पिताः, यथा केन प्रकारेण संस्कृतस्य रक्षणं भवति, गृहं गृहं प्रति संस्कृतं कथं गच्छेत्, भारतीय संस्कृतेः संरक्षणं कथं भवेत् इति सर्वं स्वमनसि निधाय कार्यं कुर्वन्तः सन्ति। अतएव निदेशकवर्येभ्यः पौनः पुन्येन धन्यवादं
वीतनोम्यहम्। ततः परं सभायां विराजमानाः संस्थानस्य वरिष्ठ प्रशासनिक अधिकारिणः श्रीमन्तः दिनेश मिश्र महाभागाः येषां सान्निध्ये योजना एषा प्रतिक्षणम् अग्रे सरति। यथा समये महोदयाः स्वप्रेरणया अस्माकम् उत्साहवर्धनं कृत्वा अस्मान् प्रकाशयन्ति। अतः महोदयानां कृते धन्यवादं ज्ञापयामि। सत्रेऽस्मिन् विराजन्ते परम विद्वांसः संस्कृत भाषायां विज्ञ विचक्षणाः मुख्यातिथयः श्रीमन्तः डॉक्टर रामभूषण विजलवाड़ महोदयाः ये प्राचार्याः सन्ति श्री लक्ष्मण संस्कृत महाविद्यालय देहरादून प्रदेशस्य। एते महोदयाः संस्कृतस्य संवर्धनाय अहर्निशं कार्यं कुर्वन्तः सन्ति तथा च गोसेवायां रक्षक तत्पराः सन्ति। अतएव महोदयेभ्यः वाक्पुष्पेण धन्यवादम् अर्पयामि। ततः परम् अस्यां सभायां विराजन्ते परमादरणीयाः श्रीमन्त बृजेन्द्र प्रसाद ममगाई महोदयाः अध्यक्षचराः उत्तराखंड विद्वत् सभा देहरादून प्रदेशम्। एते महोदयाः संस्कृत भाषायाः प्रचाराय प्रसाराय तथा च गोसेवायां स्वकीय जीवनं समर्पितः। अतः महोदयेभ्यः सश्रद्धया धन्यवादं समर्पयामि। समापन सत्रेऽस्मिन् विराजन्ते योजना प्रभारिणः श्रीमन्तः श्री भगवान सिंह चौहान महाभागाः येषां नेतृत्वे एतत् प्रशिक्षणं सम्पन्नम्। अतएव महोदयेभ्यः हृदयेन धन्यवादं विनज्मि। प्रशिक्षणम् एतत् येषां कुशल निर्देशने सम्पन्नः तादृशाः वैयाकरणाचार्यः अव्यय प्रत्यादीनां स्फुटवक्तारः श्रीमन्तः धीरज मैठानी महाभागाः सभायां शोभां वर्धयन्ति। अतएव महोदयेभ्यः सादरं धन्यवादं विज्ञापयामि। सत्रेऽस्मिन् विराजन्ते समन्वयिकाः श्रद्धेया राधा शर्मा महाभागा तथा च समन्वयकाः श्रीमन्तः दिव्यरंजन महाभागाः येषां दिशानिर्देशनं प्राप्य एते प्रशिक्षकाः स्वस्य कार्यं स्वस्य दायित्वं निर्बाधरूपेण सञ्चालयन्ति। अतः महोदयेभ्यः अहं धन्यवादं व्याहरामि। ततः परं केन्द्राध्यक्षाणां प्रधानाचार्याणां कृते अपि सादरं धन्यवादं व्याहरामि येषां सहयोगेन अस्य चक्रस्य सञ्चालनम् अभवत्। अत्र सञ्चालिकेभ्यः नीलाक्षी महोदयाभ्यः अपि अहं सादरं धन्यवादं वितनोमि। ये कार्यं इदानीं स्वस्य प्रस्तुतिम् अत्र प्रस्तुतवन्तः तेषां कृते अपि धन्यवादं व्याहरामि। जयतु भारतं जयतु संस्कृतम्। समागतानाम् अतिथीनां धन्यवादं ज्ञापितवते महोदयाय अपि सादरम् अभिवन्द्य धन्यतां निवेदये। अधुना सत्रावसाने शान्तिमन्त्रेण सम्पूर्तिः स्यादिति प्राञ्जल गुप्ता महोदयां निवेदये। कृपया शान्तिमन्त्रं करोतु। प्राञ्जल महोदय। नमः सर्वेभ्यः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतिवाणी। सदने सदने जने जने वदने जयतु चिरं कल्याणी। सत्यशील सौन्दर्य समीरः ज्ञान जला गतिसारा। छल छल कल कल प्रवहतु दिशि दिशि
पावन संस्कृति धारा, पावन संस्कृति धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखे भाग् भवेत्। ओम शांति शांति शांति। धन्यवादाः। नमो नमः।